सर्ववेदांत संसिद्ध सुतत्वाय नमो नमः श्रीवीर भक्त विज्ञान निधनाय नमो नमः शुभोदंड मंडिताय नमो नमः नित्य यौवन मांगल्य मंगलाय नमो नमः महादेव समायुक्त शरीराय देवस्य पत्रे नमः सर्वस्य देवस्य पत्रे नमः ईशानस्य देवस्य पत्रे नमः उग्रस्य देवस्य पत्रे नमः रुद्रस्य देवस्य पत्रे नमः शिवाय नमः महालक्ष्मी नमः महागौर्ये नमः ओम चंडिकाय नमः सर्वज्ञाय नमः सर्वगुणाय नमः निर्गुणाय नमः निरहंकाराय नमः सर्वगर्व विमर्धिन्ये नमः सर्वलोकप्रियाय नमः वाण्ये रूपाय नमः सतेजसे नमः भक्तरूपिण्ये नमः गुणाश्रयाय नमः गुणबद्धाय नमः सर्वकर्म विवर्जिताय नमः कामाक्षे नमः कामवर्जिताय नमः शांकर्ये नमः शांभव्ये नमः शांताय नमः चंद्रसूर्याग्निलोचनाय नमः सूर्याय नमः सूर्याय नमः भूमिष्ठाय नमः याष्टव्ये नमः जलपूजिताय नमः सरांगे नमः कृष्णपिंगलाय नमः ब्राह्मणे नमः नारायणे नमः गौत्रे नमः चंद्रामृतमृताय नमः दुष्टविकारिणे नमः ब्रह्मांडकोटिसमुत्थानाय नमः कान्तिये नमः कमलालयाय नमः आख्यायिने नारीमशेनाय नमः गणाधाराधिपत्ये नमः मोहिताय नमः शुभाय नमः शुक्राय नमः सूक्ष्माय नमः महात्राय नमः निरालसाय नमः निमग्नाय नमः हराय नमः सर्वज्ञानप्रदाय नमः आनन्दाय नमः सत्याय देवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः कृष्णाय नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः श्रीकेशाय नमः पद्मनाभाय नमः रामोदराय नमः काली महालक्ष्मी राजराजेश्वरी शरणदेवराय नमः वनस्पतिर्भव्येर्नानागन्धे सुसंयुतः अग्रे यन्त्रदेवानां धूपोऽयं प्रतिमुच्यताम् धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्యం కొబ్బరి పరిచయం అందరికి మధుప్రీతాయై నమః అని అమ్మవారి నామం ఉంది. మధు అంటే తీపి పదార్థం వాడికి ఇష్టంట. సంయుక్తమన్నినాదోజితం గృహాణమకరం దీపం త్రైలోక్యం దివరాపః భక్త్యాం దీపం ప్రయశ్చామి దేవాయ పరమాత్మనే